गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। द्वितीयमन्त्रः पठितः। तत्र द्वितीयमन्त्रे ईश्वरः एव सृजति इति कान् लोकान् सृजति इति। कान् लोकान् सृजति अत्र चत्वारो लोकाः उक्ताः तावदेव। तेषां विस्तरेण अर्थः भाष्ये उच्यते। अत एव साक्षात् भाष्यमेव पठामः, तत्र भाष्ये आयाति। लोकानां सृष्टिः भाष्ये तत् शीर्षिका अस्ति लोकानां सृष्टिः। अत्र पश्य, एवम् ईक्षित्वा। ईक्षणम् इत्यत्र दर्शनं संकल्पश्च। कदाचित् यथा पूर्वमुक्तं, कदाचित् ईक्षणं पृथक् संकल्पश्च पृथक् सृष्टिश्च पृथक् इति त्रीणि कर्माणि उच्यन्ते, तिस्रः क्रियाः। कदाचित् तत्रैव अन्तर्भाव्य द्वे एव क्रिये उच्यते, कदाचित् एकैव उच्यते। तत्तत् प्रसंगानुगुण्येन ग्राह्यम्। ओके, एवम् ईक्षित्वा ಅಂದರೆ किमीक्षित्वा इमान् लोकान् सृजै इति। असृजत ಅಲ್ಲ, किमुक्तम् इमान् लोकान् ಮಂತ್ರः ಕಃ? ಮಂತ್ರನೇ ಪಕ್ಕಕ್ಕೆ ಸಿಗಲ್ಲ ಇದು ನೋಡಿ. ಮಂತ್ರ ಒಂದು ಕಡೆ, ಅದಕ್ಕಿಂತ ಮುಂಚೆ ನಾನು ಅದೇ ಹೇಳಿದ್ದೀನಿ, ಮಂತ್ರವು ಮೇಲೇ ಇರಬೇಕು. ಏನಾಗ್ತದೆ ಅಂದರೆ ಮಂತ್ರ ಏಕತ್ರ ಅಸ್ತಿ ಭಾಷ್ಯಂ ಅಗ್ರೆ ಗಚ್ಚತಿ, ಪುನಃ ಅಪೇಕ್ಷಿतं ಚೇತ್ ಮಂತ್ರ ಕುತ್ರಚಿತ್ एव। अत एव ಮಂತ್ರः ಕಂಠಸ್ಥೋ ಭವೇತ್ ಅಥವಾ ತತ್ರ ಪ್ರತ್ಯೇಕಸ್ಮಿನ್ ಪೃಷ್ಠೆ ಉಪರಿ ಲಿಖಿತೋ ಭವೇತ್। आदिमद्वित्रा मन्त्राः तत्रैव भवेयुः, तदा पठने क्लेशः न भवति। आत्म लोकान् सृज स ईक्षता लोकान् सृज इति तद्वदामि। स ಈಕ್ಷಿತ್ವ ಇತಿ ಇದಲ್ಲಲ್ಲಪ್ಪ, ಈಕ್ಷಿತ್ವ ಹಿಂದಿನ ಮಂತ್ರದ ಪ್ರಸ್ತಾವನೆ ಮಾಡ್ತಾ ಇದೆ. ಏವಂ ಈಕ್ಷಿತ್ವ ಇತ್ಯುಕ್ತೆ ಈಕ್ಷಿತ್ವ ಯಾವುದನ್ನು? ಈ ಎರಡನೇ ಮಂತ್ರದಲ್ಲ, ಹಿಂದಿನ ಮಂತ್ರದಲ್ಲ. ಅದೇ ಸ ಈಕ್ಷತಾ ಲೋಕಾನ್ ತದೇವ ವದಾಮಿ। ತತ್ ಪೂರ್ವಮಂತ್ರಸ್ಥ ಅಂತಿಮವಾಕ್ಯಸ್ಯ ಪ್ರಸ್ತಾವನೇಯಂ ಇದಂ ಏವಮೀಕ್ಷಿತ್ವಾ ಇತಿ ವಾಕ್ಯಂ ಆಲೋಚ್ಯ ಏವಮೀಕ್ಷಿತ್ವಾ ಸ ಈಕ್ಷತಾ ಇತ್ಯವೋಚತು ಏವಮೀಕ್ಷಿತ್ವಾ। ಅತ್ರ ಭಾಷ್ಯಸ್ಯ ವ್ಯಾಖ್ಯಾನವಿದಂ ಆಲೋಚ್ಯ ಅಧುನಾ ಸಹ ಇಮಾನ್ ಲೋಕಾನ್ ಸೃಜತ ಇತಿ ದ್ವಿತೀಯಮಂತ್ರಂ। ಭಾಷ್ಯೆ ಸಹ ಆತ್ಮ ಇಮಾನ್ ಇತ್ಯಸ್ತಿ ಖಲು, ತದ್ ಭಾಷ್ಯವಾಕ್ಯಂ ದ್ವಿತೀಯಮಂತ್ರಂ ಪ್ರಸ್ತೌತಿ, ದ್ವಿತೀಯಮಂತ್ರಂ ಪರಾಮೃಶತಿ। किन्तु तत् प्रथमवाक्यम् एवम् ईक्षित्वा आलोच्य पूर्वतनमन्त्रं परामृशति। अदि एवम् ईक्षित्वा आलोच्य इत्युक्ते पूर्वस्मिन् मन्त्रे यथा उक्तं तथा ईक्षित्वा सः इत्यनेन द्वितीयमन्त्रः आरभ्यते। पूर्वोत्तरमन्त्रयोः सम्बन्धः अत्र। सः इमान् लोकान् सृजत। सः कः? स एव आत्मा। सः कः इति स एव आत्मा, यो आत्मा वा इदमेक एव अग्र आसीत्, सृष्टेः पूर्वं यो एकः एव आसीत् इति उक्तः सः आत्मा। तत्र सृष्टेः पूर्वं स एक एव आसीत्, अद्वितीयः आसीदिति यो उक्तः स आत्मा। स आत्मा इमान् लोकान् सृजत। इमान् लोकान्, इमान् इत्युक्ते इमान् लोकान् सृष्टवान् अस्ति शब्दार्थः। इमान् लोकान् असृजत, भाष्यं पठामि। इमान् इत्युक्ते लोकान्, असृजत सृष्टवान्, शब्दार्थः एव उक्तः। यथा कथम् इति अत्र आदौ शब्दार्थम् उक्त्वा तस्य तत्त्वार्थं ब्रुवते भाष्यकाराः। यथा यः बुद्धिमान्
बुद्धिमान् तक्षादि, बुद्धिहीनो तक्षादि सृष्टिं कर्तुं न शक्नोति। बुद्धिमान् तक्षादि, तक्षः कः वर्धकी, तक्षः वर्धकी। सो बुद्धिमान् तक्षादिः, तक्षादिपदेन कुलालः, कः कुलालः, तन्तुवायः इत्यादयः। तक्षादिः कथं सृजति, यथा इत्युक्ते लोके यथा दृश्यते तत्साम्येन ईश्वरस्य सृष्टिरुच्यते। आदौ लोके कथमस्ति स दृष्टान्तः दीयते, दृष्टान्तः एव विव्रियते आदौ। दृष्टान्तस्य विवरणं किमर्थं, दृष्टान्तं तु जानीमः एव। दृष्टान्तस्य विवरणस्य प्रयोजनं केन अंशेन साम्यमस्ति, दृष्टान्तेन केन अंशेन साम्यमस्ति तत् साम्यस्य अवलोकनाय दृष्टान्तगत साम्यं दार्ष्टान्ते केन अंशेन अस्ति, केन अंशेन साम्यमस्ति तस्य साम्यस्य अवलोकनाय दृष्टान्तः किञ्चित् विव्रियते। दृष्टः अन्तः, दृष्टान्त इत्युक्ते अन्तः इति निर्णयः स्वरूपं, दृष्टः इत्युक्ते सुपरिचितः ज्ञातः इत्यर्थः। यस्य स्वरूपं पूर्वमेव सुपरिचितमस्माकं सः दृष्टान्तो उच्यते। पुनः दृष्टान्तस्य विवरणं किमर्थं, दृष्टान्तस्य विवरणं किमर्थं, दृष्टान्तस्य विवरणं यदा क्रियते तत्र अपरिचितः अज्ञातः इति विवरणं न क्रियते। तर्हि किमर्थं दृष्टान्तस्य विवरणं किमर्थं क्रियते इत्युक्ते येन अंशेन दार्ष्टान्तेन साम्यं द्रष्टव्यं तस्य अवगमाय, साम्यस्य अवगमाय येन अंशेन साम्यं वहति तत् साम्यस्य अवगमाय उच्यते। अतएव कथं लौकिकदृष्टान्तं पश्य, तक्षः किमपि गृहं निर्माति, कथं निर्माति, एवं प्रकारान्। तक्ष इत्युक्ते द मेसन्, तक्षः इति मेसन्, वर्धकी इति किमुच्यते, दारुखण्डात् विविधपदार्थान् निर्माति, दारुखण्डात् विविधपदार्थान् यो निर्माति सः वर्धकी उच्यते। ತಕ್ಷಸ್ತು ಗೃಹ ನಿರ್ಮಾತ, ಮೇಸನ್ ಆಗುತ್ತೆ. ಕನ್ನಡದಲ್ಲಿ ಏನು ಹೇಳ್ತಾರೆ, ಮೇಸ್ತ್ರಿ ಅವ. ತಕ್ಷ ಇತಿ ಮೇಸ್ತ್ರಿ. ದೆನ್ ಕುಲಾಲಃ ಕುಂಭಕಾರಃ, ತಂತುವಾಯಃ ವಸ್ತ್ರನಿರ್ಮಾತಾ ಭವತಿ. ಸೊ ಏವಂ ಯಥಾ ಇಹ ಬುದ್ಧಿಮಾನ್ ತಕ್ಷಾದಿಶಿ आदिपदेन अन्ये ये निर्मातारः लोके दृश्यन्ते ते सर्वेपि एवं प्रकारान् प्रासादादीन् सृजै इति ईक्षित्वा, अत्र पश्य सः कथम् ईक्षणं करोति इति ईक्षापूर्वकसृष्टिरुच्यते। सृष्टिः ईक्षां विना सृष्टिर्न भवति। ईक्षां विना सृष्टिश्चेत् को अर्थः, अविचारितक्रिया भवति। अविचारितक्रिया इत्युक्ते यान्त्रिकक्रिया अथवा किमुच्यते आवेशपूरितक्रिया, आवेशप्रेरिता। यथा जनाः आवेशेन प्रेरिताः यत्किञ्चित् कुर्वन्ति तदनन्तरं पश्चात् तप्यन्ति, अहो एवं कृतम्, अहो एवम् अभूत् इति, हन्ता एवमभूदिति अनन्तरं पश्चात् तप्यन्ति। कुतः इत्युक्ते अविचारितकर्म तेषाम्, अविचारितकर्म इम्पल्सिव् एमोशनल् कर्म अथवा यान्त्रिकं कर्म। एतत् यान्त्रिकं नोच्यते विचारपूर्वकं कर्म। विचारपूर्वकम् इत्युक्ते किं करोमि, कं पदार्थं सृजामि, यं पदार्थं सृजामि तस्य पदार्थस्य स्वरूपं किं भविष्यति, कथं सृजामि किं सृजामि उभयमपि जानाति।
यो कुम्भकारः कुलालः अथवा कुलालः घटं निर्माति तदा घटः निर्मिष्यमाण घटः कीदृशो भवेत्? लघुघटो वा भवेत्, लघुपरिमाणो वा अल्पपरिमाणो वा भवेत्, बृहत्परिमाणो वा भवेत्, कीदृशं भवेत्, कथं भवेत् इति तस्य आकारस्य ज्ञानं भवति। कथं करोमि इत्यपि स्वयं जानाति। कथं करोति, कथं करोमि, किं करोमि, उभयमपि सम्यक् विज्ञाय करोति अथवा अभिजानन् करोति, अज्ञानेन करोति। असङ्कल्पितक्रिया इत्युक्ते हठात् असङ्कल्पनं किमपि अन्यं कर्तुं प्रवृत्तः अन्यत् किमपि जातं, तदा किं भवति? बुद्धिपूर्वकक्रिया उच्यते। अन्यत् कर्तुं प्रवृत्तः अन्यत् किमपि उत्पद्यते चेत् किमुच्यते तस्य? अन्यत् इत्युक्ते वन्। अन्यत् कर्तुं प्रवृत्तः प्रयतिते सति अन्यदभूत्। अत्र दोषः कः? अविचार इत्युक्ते ज्ञानाभावः, सामर्थ्यन्यूनता, उभयमप्यस्ति। तस्य ज्ञानं पूर्णतया नास्ति। न केवलं तत् उपादानकारणं स्वाधीने नास्ति। यत् कर्म करोति, यां क्रियां करोति, स क्रिया अपि स्वाधीने नास्ति। यस्य स्वाधीने क्रिया भवति, उपादानकारणं भवति, संकल्पश्च भवति। किं करोमि इति इदमेव उच्यते सत्यसङ्कल्पत्वं। सत्यसङ्कल्पत्वं नाम किं? यत् कर्तुं प्रवर्तते, यत् कर्तुं प्रयतते तदेव यथावदायाति। किन्तु एकं कर्तुं प्रवृत्तः किञ्चित् अन्यथा भवति। अन्यथा कर्तुं प्रवृत्तः किन्तु अन्यथा भवति। पृष्ठे सति कदाचित् वर्धकी किमपि कृत्वा आनयति। पृष्ठे सति अयिबो किमेवं कृतं, मया उक्तम् एवं भवेत् वस्तु इति पदार्थः अनेन भाव्यम्, एवमेवं भाव्यम्, एवमेवं अनेन भाव्यम् इति मया पूर्वमेव सूचयित्वा आदिष्टवान्। किन्तु त्वं यथा मयोक्तं तथा अकृत्वा किञ्चित् परिवर्त्य किञ्चित् भिन्नतया किमर्थम् अकारषीः इति पृष्टे मयापि तथैव प्रयतितं, किन्तु किं कर्तुं शक्यते, सर्वमपि अस्मत् स्वाधीने नास्ति, एवं वदति सः। सर्वमपि अस्मत् स्वाधीने नास्ति, एवं करणीयमिति चिन्तयित्वा आरब्धं, किन्तु कर्तुं प्रवृत्तः कुर्वन् किञ्चित् इतस्ततो वा किमुच्यते, हस्तं स्खलित्वा किञ्चित् परिवर्तितम् अभूत्। किं करोमि? सर्वे अपि पदार्थाः यथा पूर्वसङ्कल्पिताः यथावत् नायान्ति। सर्वेपि पदार्थाः यथा पूर्वसङ्कल्पिताः यथावत् नायान्ति। कदाचित् किञ्चित् न्यूनं किञ्चित् अधिकं वा भवत्येव। किं कारणमिदं? लौकिककर्ता अत्यन्तप्रवीणोऽपि अत्यन्तनिपुणोऽपि लौकिककर्ता सर्वज्ञः सर्वशक्तिमान् न भवति। ईश्वरः सर्वज्ञः सर्वशक्तिमान्, सर्वं स्वकीय, सर्वं वशी इत्युक्ते सर्वं स्वाधीने वर्तते। अत एव ईश्वरः सर्वज्ञः सर्वशक्तिमान् उच्यते। सर्वज्ञः सर्वशक्तिमान् इति हेतोः संकल्पं यत् कर्तुमिच्छति, यत् स्रष्टुमिच्छति, आगामि को पदार्थः आयाति इति स्पष्टतया जानाति। यत् चिन्तयति तदेव यथावत् स्रष्टुं समर्थः। किन्तु मनुष्यः सर्वम् आयोजनं करोति,
आयोजनं करोति पूर्वं किमुच्यते उत्तमनैपुण्यमस्ति इति नैपुण्यवशात् प्रयतते, तथापि कदाचित् किञ्चित् हस्तं स्खलित्वा किमपि अन्यदायाति, कश्चन अल्पोपि वा दोषमायाति। अत्यन्तनिपुणेन कृतकर्मण्यपि कृतकर्मण्यपि किञ्चित् वा दोषलेशो वा आयात्येव। कुतः? तत्र संकल्पः यथा संकल्पितं तथैव कर्तुं सर्वथा असमर्थः। सर्वथा समर्थो न भवति। सर्वथा इत्युक्ते सर्वांशेन पूर्णतया समर्थो न भवति। यो पूर्णतया समर्थः स एव सत्यसङ्कल्पः उच्यते। इति सत्यसङ्कल्पम् इत्युक्ते यच्चिन्तयति तत्करोति तावदेव। यथा संकल्पं करोति तथैव सृजति इत्येव अर्थः। किन्तु अन्ये इत्युक्ते अद्वैतेतरे जनाः प्रमुखतया माध्वानुयायिनः ईश्वरस्य सत्यसङ्कल्पत्वात् यत् कृतं तत् सत्यं भवति इति, सत्यसङ्कल्पेन सृष्टं सत्यं भवति इति। तत्र कथं ते मन्यन्ते? यत् कृतं तत् सत्यं भवेदिति नार्थः। तत्र ईश्वरः सत्यसङ्कल्पः इति शास्त्रे यदुक्तं, सत्यसङ्कल्पः इत्युक्ते ते सत्यशब्दस्य अर्थं कथं गृह्णन्ति ते? भेदः अवगतः? पुनरपि वदामि। सत्यसङ्कल्पमित्युक्ते संकल्पयित्वा सृष्टः पदार्थः सत्यो भवति इति ते मन्यन्ते। वयं मन्यामहे संकल्पं कृत्वा सृष्टपदार्थो सत्यं वा भवेत्, ऐन्द्रजालिकवद् मिथ्या वा भवेत्। ऐन्द्रजालिकेन सृष्टपदार्थाः प्रतीयन्ते तथा तथा, किन्तु सत्याः न भवन्ति। अथवा तक्षेण निर्मिताः सत्याः भवन्ति, कुलालेन निर्मिताः सत्याः भवन्ति, ऐन्द्रजालिकेन निर्मिताः मिथ्याभूताः भवन्ति। सन्तु नाम पदार्थाः सत्या वा भवेयुः मिथ्या वा भवेयुः, उभयोरपि संकल्पः अपेक्षितः। उभयविधपदार्थानां निर्माणे संकल्पः अपेक्षितः, एवं किल? किन्तु सत्यत्वं संकल्पस्य सत्यत्वं कस्मिन् अर्थे संकल्पस्य सत्यत्वमुच्यते? तैरुच्यते संकल्पितः पदार्थः सृष्टश्चेत् सत्यो भवेच्चेदेव संकल्पः सत्यः। सृष्टः पदार्थः यदा सत्यो भवति तदैव स एव सत्यसङ्कल्पः इति ते मन्यन्ते। ते तथा व्याचक्षते, किन्तु अस्माकं व्याख्यानं किञ्चित् अन्यथा अस्ति। अद्वैतिनां व्याख्यानं यथा संकल्पयति तथा करोति तावदेव। सृष्टः पदार्थः सत्यो वा भवेत् मिथ्याभूतो वा भवेत्। सृष्टः पदार्थः घटवत् सत्यो भवेत्, ऐन्द्रजालिकपदार्थवत् मिथ्या वा भवेत्। उभयत्रापि संकल्पः अपेक्षितः। ऐन्द्रजालिकः यदा सृजति तत्र संकल्पः अनपेक्षितः किम्? संकल्पेन विना सृजति किम् ऐन्द्रजालिकः? ऐन्द्रजालिकः यदा सृजते तत्रापि संकल्पपूर्वकमेव सृजति। अत्र इमं पदार्थं सृजामि, इमं पदार्थं सृजै इति ईक्षित्वा चिन्तयित्वा सृजति। तत्रापि संकल्पः अस्ति। संकल्पः अस्ति, संकल्पं कृत्वा सृजति। अतएव संकल्पस्य अर्थः, सत्यसंकल्पस्य अर्थः सृष्टपदार्थः सत्यो भवेदिति नार्थः। वयं तु तस्य सत्यसंकल्प इति समासे सत्यशब्दस्य अर्थम् अन्यथा कुर्मः। कस्य सत्यः? अत्र सत्यशब्दस्य अर्थः कः इत्युक्ते यथा संकल्पयति तथैव, संकल्पात् भिन्नं न सृजति इत्येव अर्थः। भेदः अवगतः? यथा मनसि संकल्पो भवति, एवं कर्तुमिच्छामि, एवं घटो भवेदिति यथा चिन्तयति तथैव घटः आयाति। एवं गृहं भवेदिति चिन्तयति तथैव गृहम् आयाति। ಅಂದರೆ यथा चिन्तयति चिन्तन आनुगुण्येन
ಚಿಂತನ ಅನುಸಾರೇಣೈವ ಯಥಾವತ್ ಆಯಾತಿ ಇತಿ. ಯಥಾವತ್ ತವ ಚಿಂತನಾನುಗುಣ್ಯೇನ ಯಥಾವತ್ ಪದಾರ್ಥಃ ಸೃಜ್ಯತೆ ಇತ್ಯೇವ ಸತ್ಯತ್ವಂ ತತ್ರ. ಭೇದಃ ಅವಗತಃ. ಅಂದರೆ ಯಥಾ ಮನಸಿ ಕಲ್ಪಯತಿ ತಥೈವ ಬಾಹ್ಯಂ ಬಾಹ್ಯ ಪದಾರ್ಥಃ ಆಯಾತಿ. ಕಿಂತು ತೇ ಮನ್ಯಂತೆ ಸೃಷ್ಟ ಬಾಹ್ಯ ಪದಾರ್ಥಃ ಸತ್ಯ ಏವ ಭವೇತ್, ಐಂದ್ರಜಾಲಿಕ ಮಿಥ್ಯಾ ನ ಭವೇದಿತಿ ಸತ್ಯಸಂಕಲ್ಪಃ ಇತ್ಯುಕ್ತೆ. ಅತ್ರ ಈಶ್ವರಃ ಸತ್ಯಸಂಕಲ್ಪಃ, ಮನುಷ್ಯಃ ಸತ್ಯಸಂಕಲ್ಪೋ ನ ಭವತಿ. ಕುತಃ ಯಥಾ ಸಂಕಲ್ಪಯತಿ ಯಥಾವತ್ ಕರ್ತುಂ ನ ಶಕ್ನೋತಿ. ಕುತಃ ಸೃಷ್ಟೌ ಜ್ಞಾನಂ ಪ್ರಯತ್ನಃ ಅಪೇಕ್ಷಿತಃ. ಜ್ಞಾನಸ್ಯ ಕದಾಚಿತ್ ನ್ಯೂನತ್ವಾತ್, ಜ್ಞಾನಸ್ಯ ಕದಾಚಿತ್ ನ್ಯೂನತ್ವಾತ್, ಪ್ರಯತ್ನೇ ಅಪಿ ಕದಾಚಿತ್ ಲೋಪಸ್ಯ ಸತ್ವಾತ್, ದೋಷಸ್ಯ ಸತ್ವಾತ್ ಯಥಾ ಸಂಕಲ್ಪಿತಂ ಯಥಾವದೇವ ಸ್ರಷ್ಟುಂ ನ ಶಕ್ನೋತಿ. ಕುತಃ ಜೀವಃ ಸರ್ವಜ್ಞಃ ಸರ್ವಶಕ್ತಿಮಾನ್ ನ ಭವತಿ. ತಸ್ಯ ಶಕ್ತೌ ಕಶ್ಚನ ನ್ಯೂನತಾ ಅಸ್ತಿ. ತಸ್ಯ ಸರ್ವಜ್ಞಮಪಿ ನ ಸಾರ್ವಜ್ಞತಾ ಅಪಿ ನಾಸ್ತಿ, ಸರ್ವಜ್ಞತಾ ಅಪಿ ನಾಸ್ತಿ ತಸ್ಯ, ಸ ಅಲ್ಪಜ್ಞಃ. ಜೀವಃ ಅಲ್ಪಜ್ಞಃ ಇತಿ ಯಥಾ ಸಂಕಲ್ಪಯತಿ ತಥೈವ ಕರ್ತುಂ ನ ಸಮರ್ಥಃ ನ ನಿಪುಣಃ. ಯದ್ಯಪಿ ನಿಪುಣಃ ತದಾಪಿ ಸರ್ವತಾ ಕರ್ತುಂ ಅಸಮರ್ಥಃ. ಕಶ್ಚನ ದೋಷಃ ಭವತಿ, ತಾರತಮ್ಯಂ ಭವತ್ಯೇವ, ನ್ಯೂನಾಧಿಕ್ಯಂ. ಕಿಂಚಿತ್ ನ್ಯೂನಂ ವಾ ಕಿಂಚಿತ್ ಆಧಿಕ್ಯಂ ವಾ ಭವತ್ಯೇವ. ಕಿಂತು ಈಶ್ವರ ಸೃಷ್ಟೌ ತಥಾ ನ ಭವತಿ. ಈಶ್ವರಃ ಯಥಾ ಸಂಕಲ್ಪಯತಿ ತಥೈವ ಸೃಷ್ಟುಂ ಶಕ್ನೋತಿ. ತತ್ರ ಸಂಕಲ್ಪಾನುಗುಣ್ಯೇನ ಸೃಷ್ಟಿತ್ವೇ ಏವ ಸತ್ಯತ್ವಂ. ಈಶ್ವರಸ್ಯ ಸತ್ಯಸಂಕಲ್ಪತ್ವಂ ಕಸ್ಮಿನ್ನರ್ಥೆ? ಯಥಾ ಸಂಕಲ್ಪಿತಂ ತಥೈವ. ಸಂಕಲ್ಪ ಅನುಸಾರಿತ್ವ ಸೃಷ್ಟಿ ಅಸ್ಮಿನ್ನರ್ಥೆ ಏವ ಯಥಾವತ್ವಂ, ಅಸ್ಮಿನ್ನರ್ಥೆ ಏವ ಸತ್ಯಸಂಕಲ್ಪತ್ವಂ ನ ತು ಸೃಷ್ಟಸ್ಯ ಪದಾರ್ಥಸ್ಯ ಸತ್ಯತ್ವೇ. ಸೃಷ್ಟಃ ಪದಾರ್ಥೋ ಸತ್ಯೋ ವಾ ಭವೇತ್ ಮಿಥ್ಯಾಭೂತೋ ವಾ ಭವೇತ್. ಆಯ್ತಲ್ಲ. ತೇ ಮನ್ಯಂತೆ ಈಶ್ವರ ಸತ್ಯಸಂಕಲ್ಪ ಪುನಃ ಪುನಃ ಅಸಕೃತ್ ತೇ ವದಂತಿ. ಈಶ್ವರಃ ಸತ್ಯಸಂಕಲ್ಪಃ ಅತಃ ಯತ್ ಈಶ್ವರಃ ಸೃಜತಿ ಈಶ್ವರೇಣ ಸೃಷ್ಟಃ ಸರ್ವೋಪಿ ಸತ್ಯ ಏವ ಭವತಿ, ಮಿಥ್ಯಾ ನ ಭವತ್ಯೇವ. ಕುತಃ ಈಶ್ವರಃ ಸತ್ಯಸಂಕಲ್ಪಃ. ಸತ್ಯಸಂಕಲ್ಪ ಶಬ್ದಸ್ಯ ಅಯಮೇವ ಅರ್ಥಃ. ಅತ್ರ ಅರ್ಥದ್ವಯಮಸ್ತಿ. ವಿಶಿಷ್ಟಾದ್ವೈತಿನಃ ಸತ್ಯಸಂಕಲ್ಪಸ್ಯ ಅರ್ಥಂ ಕಿಂ ಕುರ್ವಂತಿ ಇತಿ ಅಹಂ ನ ಜಾನೆ. ತೇಷಾಂ ದ್ರಷ್ಟವ್ಯಃ ತೇ ಕಮ್ ಅರ್ಥಂ ಕುರ್ವಂತಿ ಇತಿ. ಮಾಧ್ವಾಸ್ತು ಏವಂ ಅರ್ಥಂ ಕುರ್ವಂತಿ. ಅತ ಏವ ವಿಶಿಷ್ಟಾದ್ವೈತಿನಾಂ ಅರ್ಥಃ, ನಿಂಬಾರ್ಕವಲ್ಲಭಾದೀನಾಂ ಅರ್ಥಃ ಸೃಷ್ಟಸ್ಯ ಸತ್ಯತ್ವಂ ಬ್ರುವತಿ ತೇ ಬ್ರುವಂತಿ. ಸೃಷ್ಟಸ್ಯ ಸತ್ಯತ್ವಂ ಬ್ರುವಂತಿ ಸತ್ಯಸಂಕಲ್ಪ ಶಬ್ದೇನ. ಅಥವಾ ಯಥಾ ಸಂಕಲ್ಪಯತಿ ತದಾನುಗುಣ್ಯೇನೈವ ಸೃಷ್ಟೋ ಭವತಿ, ಸಂಕಲ್ಪಾತ್ ಭಿನ್ನೋ ನ ಭವತಿ. ಅಸ್ಮಿನ್ನರ್ಥೇ ವಾ ನಿಂಬಾರ್ಕವಲ್ಲಭ ರಾಮಾನುಜಾದಯಃ ಅನ್ಯೇ ಕಮ್ ಅರ್ಥಂ ಕುರ್ವಂತಿ ಇತಿ ನಿಶ್ಚಿತ್ಯ ಭಿನ್ನತಯಾ ಅರ್ಥಂ ಕುರ್ಯುಃ ನ ಜಾನೆ ಅಹಂ. ಏತೇಷಾಂ ಸರ್ವೇಷಾಂ ಅರ್ಥಾನ್ ಏಕತ್ರೀಕೃತ್ಯ ಉಪನಿಷದಿ ವಿಚಾರಃ ಕರ್ತವ್ಯಃ. ಉಪನಿಷನ್ ಮಂತ್ರೇಷು ಭಗವದ್ಗೀತಾದಿಶಾಸ್ತ್ರೇಷು ಕೋ ಅರ್ಥಃ ಅತ್ರ ಸತ್ಯಸಂಕಲ್ಪತ್ವೇನ ಉಕ್ತಃ ಅಭಿಪ್ರೇತಃ. ಉಪನಿಷದ್ ಋಷಿಭಿಃ ಉಪನಿಷದ್ ಮಂತ್ರೈಃ ಕೋ ಅರ್ಥಃ ವಸ್ತುತಃ ವಿವಕ್ಷಿತಃ. ಅದ್ವೈತಿನಾಂ ಅರ್ಥಃ ವಿವಕ್ಷಿತೋ ವಾ ಅಥವಾ ಯಥಾ ದ್ವೈತಿನಾಂ ಅರ್ಥೋ ವಿವಕ್ಷಿತೋ ವಾ. ಅತ್ರ ಮಂತ್ರೇ ನ ಕೇವಲಂ ಏಕಸ್ಮಿನ್ ಉಪನಿಷದಿ ಏಕಸ್ಯಾಂ ಉಪನಿಷದಿ ಸರ್ವಮಂತ್ರೇಷು ಕೋ ಅರ್ಥಃ ವಿವಕ್ಷಿತಃ ಇತಿ ಅಸ್ಮಾಭಿಃ ನಿಶ್ಚೇತವ್ಯಃ. ನ ತು ತರ್ಕಬಲೇನ.
मीमांसाबलेन। क्वचित् अस्माकम् अद्वैतिनां यथा व्याख्यातं तदा सो अर्थः एव उपनिषत् मन्त्रेषु युज्यते चेत् तत्र गमकम् अपेक्षितं। गमकमित्युक्ते सूचकं, लिङ्गं यथा अनुमानप्रमाणे लिङ्गं भवति धूमः। धूमः अग्नेः गमकं भवति, सूचकं लिङ्गम् अथवा सूचकं। तत्र अयमेव अद्वैतिनाम् अर्थः एव उपनिषद् मन्त्रेषु विवक्षितः इति निश्चयाय कश्चन गमकः अपेक्षितः, अथवा माध्वानामर्थः अद्वैतिनामर्थः, उभौ अपि अर्थौ गृहीत्वा मन्त्रेषु विचारः कार्यः। मन्त्रेषु को अर्थः विवक्षितः, यदि एवं विवक्षितश्चेत् तत्र किमपि मन्त्रेषु विरोधः भवति किम्? अथवा माध्वानाम् अर्थे गृहीते अत्र कश्चन विरोधो भवति किम्? अन्यमन्त्रस्य विरोधो भवति किं कुत्रचित् अन्यत्र? एवं सम्यक् विचार्य निश्चेतव्यः। भाष्यकारैः अद्वैतिनां यो अर्थः सत्यसङ्कल्पशब्दस्य अर्थः भाष्यकारबलेन वयं गृह्णीमः। भाष्यकारस्य बलेन भाष्यकारैः एवं व्याख्यातः इति वयं तम् अर्थं गृहीत्वा तदेव शिष्येभ्यो उपदिशामः, वयमपि तदेव अङ्गीकृत्य अग्रे गच्छामः। किन्तु उपनिषत् मन्त्रेषु अयमेव अर्थः विवक्षितो वा अथवा अन्योपि अर्थः विवक्षितो वा इति निश्चेतव्यः। कुत्रचित् उक्तः न स्मरामि, भाष्यकारस्य काले एवम् अर्थः नासीदिति भाति। भाष्यकारस्य काले अयं नूतनः अर्थः माध्वादिभिः कल्पितः इत्युक्ते कृतः अर्थकरणं मीन्स् एक्स्प्लेनिङ्ग्। कल्पितः इत्युक्ते एक्स्प्लेनिङ्ग् अर्थः। अयमर्थः दे हेव् टेकन् दिस् मीनिङ्ग् एन्द् अर्थः। कल्पितः इत्युक्ते दे हेव् टेकन् दिस् मीनिङ्ग्। अयमर्थः कल्पितः कृतः। अयमर्थः भाष्यकारकाले नासीदिति भाति। आसीत् चेत् तत् पूर्वपक्षत्वेन गृहीत्वा तस्य खण्डनमकार्षुः अल अकरिष्यन्। किन्तु भाष्यकारैः अयं तु पूर्वपक्षत्वेन गृहीत्वा विचारः एव न कृतः। अत एव पूर्वकाले भाष्यकारस्य काले भाष्यकारैः यो अर्थः गृहीतः स एव सर्वैर्गृहीतः इति भाति। पूर्वकाले भाष्यकाराणां काले अत एव भाष्यकारः इमं पूर्वपक्षत्वेन गृहीत्वा निरासः न कृतः अल्लवे। यदा अनन्तरकाले अर्थान्तरं क्रियते चेत्, अर्थान्तरकरणम् इत्युक्ते कल्पनं, टेकिङ्ग् अनदर् मीनिङ्ग्, इण्टर्प्रिटिङ्ग्। यदि अन्यथा इण्टर्प्रिट् कश्चन करोति चेत् तेषाम् अर्थः अस्माकम् अर्थः उभौ अपि परीक्षा कतरः अर्थः उपनिषत्सु विवक्षितः इति विचार्य निश्चेतव्यं भवति। अन्ते सृष्टिसन्दर्भाः कुत्र कुत्र सन्ति, सृष्टिप्रसङ्गाः उपनिषन्मन्त्रेषु कुत्र कुत्र सन्ति। एकैकोऽपि मन्त्रः पुनः पुनः परीक्षितव्यः। तत्र एवमर्थे गृहीते अस्ति कश्चन मन्त्रः अनेन विरोधं गच्छति, अथवा माध्वार्थे गृहीते सति कश्चन मन्त्रः विरोधं गच्छति इति विचार्य निश्चेतव्यः। मया तु न कृतः, अत एव त्यजामि अत्र। ಇದು ನಾನು ಮಾಡಲಿಲ್ಲ, ಅದರಿಂದ ಬಿಡ್ತೀನಿ, ನಾನು ಭಾಷ್ಯಕಾರ ಬಲಾತ್ ಭಾಷ್ಯಕಾರರು ಹೇಳಿದ್ದಾರೆ ಎಂದು ಒಪ್ಪಿಕೊಂಡು ಹೋಗ್ತೀನಿ. ಅಸ್ಮತ್ ಸ್ವಾಮಿನಾಂ ಶಿಷ್ಯ ಇತ್ಯುಕ್ತೆ ಅನುಯಾಯಿನಃ अनुयायिने अहम् अवोचं वयं रामानुजमाध्वादीनां व्याख्यानं गृहीत्वा यथा भाष्यकाराणां तथा तेषामपि गृहीत्वा उपनिषत् मन्त्राः साक्षात् विचारयितव्याः। उपनिषत् मन्त्रान् साक्षात् विचार्य उपनिषत् मन्त्रेषु येषु विविध अर्थेषु अद्वैतिनाम् अर्थः विशिष्टाद्वैतिनां द्वैतिनां रामान् निम्बार्कवल्लभादीनां ये विविध अर्थाः सन्ति, येषु अनेकेषु अर्थेषु कथमः अर्थः उपनिषत् मन्त्रे विवक्षितः इति विचार्य निश्चेतव्यः
किन्तु वयं तु भाष्यकारैः यो अर्थः क्रियते तमेव गृहीत्वा अग्रे गच्छामः। किन्तु वयं तु भाष्यकार अनुयायिनः शङ्करभगवत्पाद अनुयायिनः इति तैः यो अर्थः क्रियते तदेव उपनिषत् विवक्षितः इति गृहीत्वा अग्रे गच्छामः। तस्यापि विचारं न कुर्मः वयं। कुतः? अस्मासु भाष्यकारे श्रद्धा अस्ति इति। किन्तु अन्ये आक्षिपन्ति, अन्ये न ते भाष्यकारस्य अनुयायिनः, ते आक्षिपन्ति अथवा अन्यथा व्याचक्षते, अन्यथा अर्थं कुर्वन्ति अथवा आक्षेपं कुर्वन्ति। अस्तु, तेषां स्वातन्त्र्यमस्ति, आक्षिपेत्, अन्यथा वा अर्थं कुर्यात्, किन्तु कृतः अर्थः, तैः कल्पितः अर्थः उपनिषत् मन्त्रे विवक्षितो न वा इति अस्माभिर्परीक्षा कर्तव्या। एवं मया सूचिते सति सो वदति, किमर्थं तथा साक्षात् मन्त्राणां विचारः, साक्षात् मन्त्राणां विचारे कृते किमपि भाष्यकारात् भिन्नो अर्थो आयाति किं, भिन्नः अर्थः आयाति किम्? एवं पृच्छति। मयोक्तं भिन्नः अर्थः इति, भिन्नार्थस्य ग्रहणाय साक्षात् मन्त्रः विचारितव्यः इति मया नोच्यते। भाष्यकारात् भिन्नार्थग्रहणाय मन्त्रः विचारितव्यः। भाष्यं पृथक् कृत्वा पृष्ठतः स्थाप्य, भाष्यं पृष्ठतः स्थापयित्वा साक्षात् मन्त्रः विचारितव्यः। किमर्थं विचारः? मयोक्तं मन्त्रेषु विचारितेषु पुनः परीक्षितेषु भाष्यकारोक्तार्थः एव आयाति, किन्तु कथम् आयाति विचारितव्यः इत्युक्ते किमर्थम् अनपेक्षितं, वृथायासः। एवं वदति। भाष्यकारैः यो कृतः स एव पर्याप्तः। एवं वदति। मया किं वक्तव्यम्? अत एव त्यक्तम्। इतोपि अग्रे कथनेन न किमपि प्रयोजनं, स न शृणोति इति मया त्यक्तं। किन्तु अत्र मम उद्देशः त्वया अवगत इति मन्ये। किमर्थम् एवं विचारकरणस्य आवश्यकता, एवं साक्षात् मन्त्राणां विचारकरणस्य आवश्यकता मया अत्र प्रतिपाद्यते, प्रत्युपस्थाप्यते। किमर्थम् इति जानासि इति मन्ये, अवगतं, कारणम् अवगतं। केन किं भवति? मन्त्रेषु अयमेव अर्थः विवक्षितो न वा इति स्पष्टमायाति। यदि अन्येन आक्षेपः कृतश्चेत् आक्षिप्तः अर्थः इति निरस्तो भवति मन्त्रेषु अविवक्षितत्वात्। माध्वादीनाम् अर्थः अत्र अविवक्षितः इति स्पष्टः निश्चेतव्यः। तत्र प्रबलं गमकं भवेत्, सूचकम्। अयमेव अर्थः विवक्षितः इति प्रबलगमकम् अन्वेष्टव्यम्। मन्त्रेषु कुत्रचित् सूचना दृश्यते, गमकं दृश्यते, प्रबलं गमकं। प्रबलमित्युक्ते निरसितुं न अशक्यमानं, निरसितुम् अशक्यमानं प्रबलं गमकं भवेत्, कारणं भवेत्, लिङ्गं सूचकं भवेत्। तादृशाय अन्वेष्टव्यः। अत एव मया न कृतः इति अत्र त्यजामि, अग्रे गच्छामः ಅಲ್ಲವೇ? ನೀನು ಗಮನಿಸು ಮುಂದೆ. ನಾನು ಅದೇ ಹೇಳಿದ್ದೀನಿ, ರಿಸರ್ಚ್ ಕರಣಾಯ ಶೋಧನಾಯ ಪರೀಕ್ಷಣಾಯ ಇತೋಪಿ ಅವಕಾಶः अस्ति, बहु अंशेषु अस्ति। कुतः? अनन्तरकाले बहुभिः अन्यथा अर्थः कृतः, तर्हि तैः कृतः अर्थः तत्र अस्ति न वा? अत्र विचारणीय अंशः कः इति मया स्पष्टीकृतः ಅಲ್ಲವೇ? ವಿಚಾರವು ಏನು ಮಾಡಬೇಕು, ನಾನು ಅದೇ ಹೇಳಿದ್ದೀನಿ, ಚರ್ಚಾತಃ ಪೂರ್ವಂ ಮಧ್ಯಸ್ಥಃ ಆದೌ ವಿಷಯಃ ಪ್ರಸ್ತೋತವ್ಯಃ. ಬ್ರಹ್ಮಸೂತ್ರಭಾಷ್ಯ ಚರ್ಚಾ ಏವಮೇವ ಭವತಿ. ವಿಷಯಃ ಇತ್ಯುಕ್ತೆ ಕಂ ವಿಷಯಂ ಅಧಿಕೃತ್ಯ ಅತ್ರ ಚರ್ಚಾ ಕ್ರಿಯತೆ. ಆದೌ ವಿಷಯಃ ಪ್ರತಿಪಾದಿತವ್ಯಃ. ತತಃ ವಿಷಯಾತ್ ಪರಂ ಇದು ಏನಪ್ಪ ಮಾಡು, ಅವರ ಸಾಂಬ್ರಾಣಿ ತಂದ ಮಾಡು. ಪ್ರವಚನ ಆದ ನಂತರ ಆದರೆ ಚೆನ್ನಾಗುತ್ತಿತ್ತು. ಮಾಡಿ ತಂದಿದ್ದೀಯಲ್ಲ ಈಗ ಮೊದಲು. ಹಾಂ, ಮಾಡ್ಕೊಂಡು ಬಾ, ಬೇರೆ ರೂಮ್ಗಳಲ್ಲೆಲ್ಲ ತರಿಸ್ಕೊಂಡು ಬಾ.
सो किं वदामि, मध्यದಲ್ಲಿ विक्षेपो अभूत्। विषयः ब्रह्मसूत्रे एवं विचारो भवति। विचारक्रमः, विचारप्रक्रिया। आदौ विषयः उच्यते, इमं विषयं टापिक्, विषयमित्युक्ते टापिक् उच्यते, इमं विषयमधिकृत्य विचारः। विचारः किमर्थः? यत्र विवादो अस्ति तत्रैव विचारः। विवादो अस्ति, सन्देहो अस्ति। सन्देहः अस्ति चेत्, विवादः अस्ति चेत् विचारः करणीयः। विवादः कः, सन्देहः कः? यदि कस्यचित् वाक्यस्य अर्थः स्पष्टतः एव गृह्यते, विचारः किमर्थः? विचारः इत्युक्ते डिस्कशन्। विचारः किमनपेक्षितः? यत्र एकस्य वाक्यस्य, कस्यचन वाक्यस्य अर्थः अन्यथा कर्तुं शक्यते, अन्यथा अर्थः आयाति। एवमपि भवेत्, एवमपि भवेत्, एवमपि भवेत्। एवं विविध अर्थाः प्रतीयन्ते। प्रथमपर्यायपठनेन आपाततः इत्युक्ते सूपर्फिशियल् आपातदर्शनेन यदि विविध अर्थाः प्रतीयन्ते, प्रतिभान्ति, तदा येषु अर्थेषु कथमः अर्थः अत्र विवक्षितः, येषु विविधेषु अर्थेषु कथमः अर्थः वस्तुतः विवक्षितः इति तस्य निश्चयाय विचारः कर्तव्यः। आदौ विषयं प्रस्तौति, ವಿಷಯ ಹ್ಯಾಸ್ ಟು ಬಿ ಪ್ರೆಸೆಂಟೆಡ್. ಇದಕ್ಕೆ ಕನ್ನಡಿಗರು ಏನು ಹೇಳ್ತಾರೆ? ಮಂಡನಂ ಹೇಳ್ತಾರೆ. ಮಂಡನಂ ಇತ್ಯುಕ್ತೆ ಡಿಫೆನ್ಸ್ ಆಗುತ್ತದೆ. ಮಂಡನ ಶಬ್ದಸ್ಯ ಅರ್ಥಃ ಡಿಫೆನ್ಸ್ ಭವತಿ. ಅತ್ರ ಡಿಫೆನ್ಸ್ನ ಪ್ರಸ್ತಾವः ಇತ್ಯುಕ್ತೆ ಪ್ರೆಸೆಂಟೇಷನ್. ಆದೌ ವಿಷಯः ಪ್ರಸ್ತೋತವ್ಯः, ಅನಂತರಂ ತಸ್ಮಿನ್ ವಿಷಯೇ ಸಂದೇಹಃ ಕಃ, ವಿವಾದಃ ಕಃ. विवादः अथवा सन्देहः प्रस्तोतव्यः, अनन्तरं विचारः आरभेत. विचारे आरब्धे सति कश्चन कमपि पक्षं गृह्णाति. तत्र विविधपक्षाः सन्ति चेत्, पक्षाः इत्युक्ते विविधसम्भावित अर्थाः, अयमपि अर्थः सम्भाव्यते, अयमपि सम्भाव्यते, अयमपि सम्भाव्यते, अयमपि सम्भाव्यते, कदाचित् द्वौ अर्थौ, कदाचित् त्रयो अर्थाः, कदाचित् चत्वारो अर्थाः, कदाचित् ततोपि अधिक अर्थाः. विविध अर्थानां यत्र सम्भावना अस्ति, कश्चन पुरुषः तेषु अर्थेषु तेषु अर्थेषु एकतमम् अर्थं गृहीत्वा अयमेव अर्थः विवक्षितः इति गृहीत्वा तमेव समर्थयति, मण्डयति. किमर्थं? तत्र कारणं ददाति. अनन्तरमन्त्रे एवमस्ति, पूर्वं मन्त्रे एवमस्ति, तत्र युक्तिं प्रदर्शयति, मीमांसां करोति, अनन्तरं मन्त्रम् आनयति. अन्यत्र उपनिषत्सु कुत्रचित् समानस्थले इत्युक्ते सदृशविषये, समानस्थले इत्युक्ते समानविषयप्रतिपादनस्थले. अन्यत्र उपनिषत्सु अस्यैव विषयस्य प्रतिपादनप्रसङ्गे अन्य उपनिषत्सु कुत्रचित् स्पष्टः उक्तश्चेत् तम् आनीय अयमर्थः तत्र अन्यत्र उक्त मन्त्रानुगुण्येन ग्राह्यः इति एवं स्वकीयकारणानि प्रदर्शयन्, स्वकीयकारणानि प्रस्तूय मीन्स् प्रेजेण्टिङ्ग्. स्वकीयकारणानि प्रस्तूय सः कमपि अर्थं निश्चिनोति. अन्यः न स अर्थः न युज्यते इति अन्यथा अर्थं करोति. कुतः? तस्य तेन प्रदर्शितयुक्तौ दोषः अस्ति. तेष प्रदर्शितयुक्तौ वा मीमांसां या दोषान् प्रदर्श्य सः न युज्यते, अयमेव अर्थः विवक्षितः इति अन्यथा वदति. अन्यः पुनः अन्यथा वदति. एवं परस्परचर्चां कृत्वा अन्ततो गत्वा सर्वसम्मतः अर्थः निश्चेतव्यः. वास्तविकः मन्त्रेषु विवक्षितो अर्थः कः? इयं चर्चायाः रीतिः ब्रह्मसूत्रे आदृतः. ब्रह्मसूत्रभाष्ये भगवत्पादैरादृतः विचारक्रमः. अवगतः? एवमेव अस्माभिः विचारः करणीयः. मध्यस्थः
यो प्राड्विभागः भवति मध्यस्थः आदौ विषयं प्रस्तुवीत, सन्देहमपि प्रस्तुवीत, अनन्तरम् एकैकपण्डिताय वदेत्, अस्तु भवान् पक्षं गृह्णातु। एकैकं पक्षं गृहीत्वा स्वकीयपक्षं गृहीत्वा स्वकीयतात्पर्यं प्रतिपादयतु। तदर्थं प्रतिपादनाय युक्तिः, मीमांसा इत्यादिकं यद्यदपेक्षितं तत्तत् प्रतिपादय। अन्यः तत् विप्रतिपत्तिं तस्मात् विप्रतिपत्तिं प्रदर्शयन्, विप्रतिपत्ति इत्युक्ते डिफरेन्स्, मतभेदं प्रदर्शयन् तथा न युज्यते इति तत्र दोषं प्रदर्श्य आत्मनः पक्षं प्रस्तौति। सः पुनः अनेन द्वितीयेन प्रदर्शितपक्षे को दोषः अस्ति इति तं प्रदर्शयन् स्वकीयपक्षं समर्थयति। एवं पक्षप्रतिपक्षं गृहीत्वा एवं विवदतः। एवं विवादे कृते सति अन्ततो गत्वा सर्वेषां युक्तिः गृहीत्वा को युक्ति सर्वसम्मतः, का युक्ति सर्वसम्मता भवति, तत्र उपनिषत् मंत्रानुगुण्येन भवति इति निश्चित्य मंत्रे को अर्थः विवक्षितः, कथमः अर्थः वस्तुतः विवक्षितः, सर्वथा निर्दुष्टः पक्षः सिद्ध्यति। को अर्थः निर्दुष्टतया सिद्ध्यति। यो अर्थः निर्दुष्टतया सिद्ध्यति स एव विवक्षितः इति निश्चेतुं शक्यते। अयं विचारसरणिः, इयं विचारसरणिः, एवं विचारकार्यः। ಚೆನ್ನಾಗಿ ಬ್ರಹ್ಮಸೂತ್ರ ಎಷ್ಟು ಚೆನ್ನಾಗಿದೆ ನೋಡಿ. ಅತ್ರಾಪಿ ಏವಂ ಅಯಂ ಅಂತ ಇವರು ಹೇಳ್ತಾರೆ. ಭಾಷ್ಯಕಾರರು ಹೇಳಿದಾರಲ್ಲ, ಇನ್ನೇಕೆ ಭಾಷ್ಯಕಾರ ಈ ಅರ್ಥ ಕುತಃ ಪುನಃ ಮಂತ್ರಾಣಾಂ ವಿಚಾರः किमर्थः एवं वदति। यदि साक्षात् मंत्रेषु विचारितेषु कश्चन अर्थः अन्यथा आयाति किं तर्हि किमर्थः? यत् अन्यथा आयाति चेत् तदैव विचारः कार्यः। एवं भवति। यदि अन्यथा नायाति चेत् भाष्यकारेण कृतः तमेव अङ्गीकृत्य अग्रे गच्छामः। भाष्यकारात् अर्थो अन्यो भवेत् न वा भवेत्, किन्तु भाष्यकारेण यो अर्थो कृतः, यो अर्थः कृतः, स अर्थः वस्तुतः मंत्रेषु विवक्षितो न वा। अस्माभिः विचार्य अवगन्तव्यो अथवा केवल भाष्यकार बलादेव भाष्यकारेण उक्तत्वात् अङ्गीकुर्मः इति एवम् उक्ते ते मन्यन्ते भाष्यकारः कः? अस्माकम् उपनिषत् प्रमाणं न तु भाष्यकारः। ते मन्यन्ते उपनिषत् प्रमाणं न तु शङ्कराचार्य प्रमाणम् इति कुत्रचिदपि नास्ति। उपनिषत् प्रमाणम्। अतएव उपनिषत् वाक्येषु यो अर्थः विवक्षितः, उपनिषदां तात्पर्यं किं, तात्पर्यं यद्भवति तदेव गृह्णीमः, तदेव अङ्गीकुर्मः। अतएव भाष्यकारैः यो अर्थः गृहीतः स अर्थः वस्तुतः मंत्रेषु अस्ति न वा, विवक्षितो अस्ति न वा इति विचार्य निश्चिते सति किं भवति? अस्माकं विचारबुद्धिर्भवति, मंत्राणाम् अर्थः साक्षात् अवगतो भवति। यदि केनचित् यः कश्चन साक्षात् मंत्रमेव विचारणाय आनयति चेत् विचार्य च निश्चेतुं शक्नुमः। तेन किं भवति? भाष्यकाराणामपि अर्थः पुष्टीकृतो भवति। अहो भाष्यकारैरपि स एव उपनिषत् मंत्रेषु कथं सूक्ष्मः अर्थः यथावत् गृहीतः भाष्यकारैरिति भाष्यकारस्य विचारशक्तिरपि अस्माभिर्ग्राह्यते, अस्माभिरवगम्यते। अहो भाष्यकारैः कियत् स्पष्टतया अयम् अर्थः गृहीतः इति निश्चितः इति। एवं किल? अस्तु। अतएव ते मन्यन्ते। अत्र तु सत्यसङ्कल्पः इत्येव उक्तो मया, तदुक्त्वा समापयामि अद्य। सत्यसङ्कल्पः इत्युक्ते अस्माभिः सङ्कल्पानुगुण्येन सृष्टिः, सत्यत्वम् अस्मिन्नेव अर्थे। ते मन्यन्ते न सङ्कल्पे यत् सृज्यते सृज्यमानस्य सत्यत्वं न तु मिथ्यात्वम् इति वदन्ति। अत्र संदेहो आयाति, ऐन्द्रजालिकोऽपि संकल्पपूर्वकं सृजति न वा?
ಇಂದ್ರಜಾಲಿಕೋಪಿ ಸಂಕಲ್ಪೇನ ಸೃಜತಿ ತತ್ ಯಥಾ ಸಂಕಲ್ಪಿತಃ ಸತ್ಯಮೇವ ಭವತಿ ಕಿಂ ಇಂದ್ರಜಾಲಿಕೇನ ಸಂಕಲ್ಪಿತೋ ಪದಾರ್ಥಃ ಸತ್ಯಮೇವ ಭವತಿ ಕಿಂ ಸಹ ಸಂಕಲ್ಪ್ಯ ಸೃಜತಿ ಕಿಂತು ಸಂಕಲ್ಪಾನುಗುಣ್ಯೇನ ಸೃಜತಿ ತತ್ರ ಸತ್ಯಂ ಯಥಾ ಸಂಕಲ್ಪಿತಂ ತಥೈವ ಸೃಜತಿ ಅಹಂ ವೃಕ್ಷಂ ಸೃಜಾಮಿ ಇತ್ಯುಕ್ತೆ ವೃಕ್ಷಂ ಸೃಜತಿ एवं किल पुस्तकं सृजामि पुस्तकं कल्पयामि इत्येन्द्रजालिकः पुस्तकमेव कल्पयति एवं किल यत् कल्पयामि इत्युक्ते इति संकल्प्य सृजति तदेव सृजति किन्तु संकल्पानुगुण्येन सृष्टिः किन्तु सृज्यमानस्य सत्यत्वं न वा इति स तु अन्यः विषयः इति अद्वैतिनां अभिप्रायः अल्लवे ಇವತ್ತು ಸಾಕು ಮಿಕ್ಕದೀಗ ಕಂಟಿನ್ಯೂ ಮಾಡೋಣ ಇದು ಪ್ರತಿಯೊಂದು ವಿಷಯದಲ್ಲಿ ಅನೇಕ ವಿಷಯಗಳು ಬರುತ್ತವೆ ಕೇವಲ ಭಾಷ್ಯವನ್ನೇ ಇಟ್ಕೊಂಡರೆ ಈ ಸೂಕ್ಷ್ಮಗಳೆಲ್ಲ ಬರಲ್ಲ ಅಲ್ಲವೇ ಭಾಷ್ಯಾತ್ ಅತಿರಿಕ್ತ ಅಂದರೆ ಭಾಷ್ಯದಲ್ಲಿ ಹೇಳಿದ್ದು ಯಾವುದೂ ನಾವು ಬಿಡುತ್ತಾ ಇಲ್ಲ ಬಿಟ್ಟು ಭಾಷ್ಯಾತ್ ಅತಿರಿಕ್ತಮಪಿ ಕಿಮಪಿ ವಿಚಾರಂ ಕುರ್ಯಾತ್ ತೇನ ಅನ್ಯೇ ಬಹವೋ ವಿಷಯಾಃ ಸ್ಪಷ್ಟೀಭವಂತಿ ಅಸ್ತು ನಾ ಓಂ ಶಾಂತಿ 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 ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿ ಓಂ ತತ್ಸತ್